व्याख्या मुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। किञ्चित् कार्यप्रभावात् तत्र मध्ये व्यवधानं जातम्। अद्य पुनः वयं महाभाष्य विचारे प्रवर्तामहे। विचारः प्रचलति यत् अंगाधिकारे येन विधिस्तदन्तस्य इति सूत्रस्य किं प्रयोजनं वर्तते। तत्र प्रयोजनं महत् स्वप्रणतॄणां दीर्घविधौ इति विषये विचारः सञ्जातः। अद्य विचारः भवति पद्युस्मदस्मदस्थ्याद्यनडुहो नुम्। अत्र अंगाधिकारे एतस्य प्रयोजनं वर्तते। पूर्वं पदभाव विषये प्रयोजनं विचार्यते। पदभावः प्रयोजनम्। द्विपदः पश्। अत्र पादः पत् इति सूत्रं वर्तते। पदशब्दान्तं यदङ्गं तस्य लोपः स्यात् इति पादः पत् इति सूत्रस्य अर्थः। तो पदशब्दान्तं यदङ्गम् अत्र वर्तते द्विपादो इति शब्दः। तस्य अवयवस्य पात् शब्दस्य तत्र पदादेशः भवति। तेन द्विपदः पश्य इति रूपं जायते। अत्र अंगाधिकारे एतस्य प्रयोजनं भवति। अत्र येन विधिस्तदन्तस्य इति सूत्रेण अत्र तदन्तभावस्य सत्त्वात् पाद शब्देन अत्र द्विपाद इति शब्दस्य ग्रहणं भवति। तेन तद्घटकस्य पदशब्दस्य पदादेशे सति अत्र द्विपदः पश्य इत्यादि रूपं जायते। चेत् एतत् सूत्रं न स्यात् तर्हि पादशब्दस्य पदादेशः अत्र द्विपाद इत्यत्र न भवितुमर्हति। अत्र प्रश्नः भवति, अयि भो, किं स्वतन्त्रेण पादशब्दस्य कुत्रापि प्रयोगो दृश्यते वा इति धिया प्रश्नः भवति भाष्यकारस्य। अस्ति चेदानीं कश्चित् केवलः पादशब्दः यदर्थः विधि स्यात्, अर्थात् पादः पत् इति सूत्रस्य तत्र प्रवृत्तिर्भवेत्। एवं भूतः कश्चन पादशब्दः स्वतन्त्रतया प्रयुक्तो विद्यते वा न वा इति विचारः। एतस्य विषये पूर्वं भाष्यकारः स्वयमेव उत्तरति नास्ति इत्याह। अर्थात् केवलं पादशब्दस्य प्रयोगः न कुत्रापि भवति। यत्र कुत्रापि पादशब्दस्य प्रयोगः भवति तर्हि तदन्तस्यैव प्रयोगः दृश्यते, यथा द्विपाद चतुष्पाद इत्यादि स्थलेषु। एतद् विषये पुनः आक्षेपः भवति, यदा पादशब्दः नास्ति तो एवं तर्हि अंगाधिकारे प्रयोजनं नास्ति पादशब्दस्य इति कृत्वा पदाधिकारस्य इदं प्रयोजनम् उक्तम्। पदाधिकारस्य विषये प्रयोजनम् अस्ति। किं प्रयोजनं वर्तते?
हिमकाशिहतिषु च अत्र प्रयोजनं दृश्यते। अत्र किं भवति, एकं सूत्रं वर्तते पादस्य पदाज्यातिगोपहतेषु। तत्र जी अतिगोपहत आदि शब्देषु परेषु पाद शब्दस्य पद इत्यन्त आदेशः भवति। तस्यैव पादस्य इति शब्दस्य हिमकाशिहतिषु च इत्यत्र अनुवृत्तिर्जायते। तेन तत्र पद्यत्यदर्थे इति सूत्रेण अत्र पादशब्दस्य पत् इति आदेशः भवति हिमकाशिहतिषु परेषु। तेन पद्धिमं पत्काशी पद्धतिः इति रूपं जायते। तो अत्र पादस्य पद इति आदेशः भवति स्वतन्त्रतया। तो पदाधिकारी विषये अत्र प्रयोजनं भवितुमर्हति। यथा अत्र पत्काशी इति भवति, पत्काशिनौ पत्काशिनः। तो यथा पत्काशिनः काशिनौ पत्काशिनः इति रूपं भवति, तथैव परम पत्काशिनौ परमपत्काशिनः एवं प्रयोजनम् अत्र भवितुमर्हति। किं यतोहि अत्र पदशब्दः स्वतन्त्रतया गृह्यते। अत्र पदाधिकारविषये इदं प्रयोजनं भवितुमर्हति। तत्र पुनः प्रश्नः भवति, यदि तर्हि पदाधिकारे पादस्यतन्त्रं भवति, पादस्य पदाज्यादिगोपहतेषु यथा इह भवति पादेन उक्तं पादोपहतम्, एवं अत्रापि स्यात् दिग्धपादेन उक्तं दिग्धपादोपहतमिति, दिग्धपदोपहतमिति। अत्र पदाधिकारे पादस्यतन्त्र विधि यदि भवति तो अन्यत्रापि भवितुमर्हति। यतोहि एकत्रैव तत्कार्यं नैव जायते, अन्यत्रापि तस्य प्रवृत्तिः भवितुमर्हेत्। यथा हिमकाशिहतिषु एतेषु परेषु पादशब्दस्य पद इति आदेशः भवितुमर्हति पदाधिकारस्य विषये। तत्र तदन्तविधिः भवितुमर्हेत्। तेन परमपत्काशिनो परमोत्पाशिनः इत्यस्यापि रूपस्य सिद्धिर्भवितुमर्हेत्। तर्हि अयमपि प्रयोगः भवितुमर्हति। पादस्य पदाज्याति गोपहतेषु अत्र पादस्य पद इति आदेशः भवति। तत्र जी अति गोपहत इत्यादि शब्देषु परेषु यथा पादेन उपहतम् इति पादोपहतम्, अत्र उपहत शब्दः परे भवति, तेन अत्र पदादेशः भवति। एवमेव दिग्धपादेन उपहतम् दिग्धपादोपहूतम् अत्रापि स्यात्, किन्तु अत्र न भवति। फलतः भाष्यकारः समाददाति एवं तर्हि अंगाधिकारः एव प्रयोजनं वर्तते, पदाधिकारः तस्य प्रयोजनं न भवितुमर्हति। तत्र प्रश्नः भवति, ननु चोक्तं नास्ति केवलः पादशब्दः, अर्थात् पादशब्दः स्वतन्त्रतया अस्त्येव नहीं, तर्हि कथम् अत्र प्रयोजनं पादशब्दस्य भवितुमर्हेत्। सर्वत्र पादशब्दः पादशब्दान्तत्वेनैव प्रयुक्तः दृश्यते। तदा भाष्यकारः उत्तरति एवं नास्ति, स्वतन्त्रतयापि पादशब्दः भवितुमर्हति। यथा पदगतौ धातुः भवति, तस्मात् तत्र णिच् प्रत्ययः क्रियते, तेन पादयति पादयतः पादयन्ति इति रूपं जायते। तो पादयति इति विग्रहे अत्र क्युप् प्रत्यये कृते सति पाद इति शब्दः निष्पद्यते, स्वतन्त्रः पादशब्दः। ततः सः पादशब्दः अत्र प्रयोगः भवितुमर्हति स्वतन्त्रतया। पादौ पादः, पादं पादौ पदः, पदे एवं रूपेण तत्र स्वरूपं भवितुमर्हति।
एवमेव युष्मत् शब्दः अस्मत् शब्दः। अत्र युष्मत् शब्दस्य स्मत् शब्दस्य तत्र यूय वयौ जस् इति सूत्रेण यूय इति आदेशः वय इति आदेशः भवति। तत्र अत्रैव स्यात् अतियुम अतिवयम इत्यत्र युष्मत् अति युष्मत् शब्दस्य अति अस्मत् शब्दस्य शब्द घटकस्य युष् भागस्य अस्म भागस्य अत्र यु वै इति आदेशः न भवितुमर्हति। स्माद्धेतोः अंगाधिकारे एतदपि प्रयोजनं वर्तते। एवमेव अस्त्यादि यथा अस्थितस्य तक्षणाम् अनङ् उदात्तः ईश्वरेण अस्त्यादीनाम् अनङ् आदेशः भवति। तो अस्त्यादीनामेव तत्र ग्रहणं स्यात्। परम परमास्थि इति शब्दस्य ग्रहणं परम शक्ति इत्यस्य ग्रहणं न स्यात्। यदा एतत् सूत्रम् अंगाधिकारे प्रयुज्यते तदा अत्रापि भवितुमर्हति। अतः एतत् प्रयोजनं वर्तते। एवं अनुडुः शब्दः षडोरामुदात्तः अत्र चतुर्डोरामुदात्तः। तो अत्र अनुडुः शब्दस्य आम इति आदेशः भवति सर्वनास्थाने परे। तर्हि अनुडुः इति शब्दस्य तु स्यात् किन्तु परमनुडुः इति शब्दस्य न स्यात्। तत्रापि भवेत् इति कृत्वा अत्र येन विधिस्तदन्तस्य इति सूत्रस्य अंगाधिकारे प्रयोजनं भवति। एवं भूतानि एतानि प्रयोजनानि तत्र प्रदत्तानि। अपरमपि प्रयोजनं भाष्यकृता प्रदर्श्यते। जीव पथि मथि पुं गो सख चतुर्नडुः त्रिग्रहणं प्रयोजनम्। यथा दिव शब्दः दिव शब्दस्य प्रयोजनं भवति। दिव औत् अत्र द्यौः इत्यत्र विषयः सुदिवि इत्यस्मात् न स्यात्। अतः एतस्मात् अनेन सूत्रेण तत्र तदन्त विधेः सत्त्वात् तत्रापि तस्य प्रवृत्तिर्भवति सुद्यौः इति रूपम् अपि जायते। एवं पन्थाः अत्रापि तत्र पथि पथि रुक्षाणामनङ् उदात्तः सूत्रेण अत्र अनङ् भवति। पथिन इत्यत्रैव स्यात् सुपथिन इत्यत्र न स्यात्। तत्र प्रवृत्तये येन विधिस्तदन्तः सूत्रेण तत्र तदन्त विधिर्भवति। एवं मंथाः परम मंथाः पुमान् परम पुमान् अत्रापि तथैव प्रवृत्तिर्जायते। एवं गौः सुगौः गोत्रणीति अत्र निदद्भावः भवति। तेन वृद्धौ सत्यां गौः इति रूपं जायते। तो गौः इत्यत्र तु स्यात् सुगौः इत्यत्र न स्यात्। तदन्त विधि न अत्रापि प्रवर्तते। एवं अत्र सखा सखायो सखा है। तो अत्रापि केवलं सखि शब्दादेव कार्यं स्यात् परम सखि इति शब्दात् न भवितुमर्हति। अत्र परम सखि इत्यत्र बहुव्रीहि समासः न तु अत्र तत्पुरुषः। चेत् तत्पुरुषः स्यात् तर्हि राजः सखिभ्यश्टच् इति न टच् स्यात्। तेन परम सखा इति रूपं न भवति। तो परमः सखा यस् इति परम सखा एवं रूपेण अत्र बहुव्रीहि समासं विधाय अत्र कार्यं करणीयम्। अत्र अनुडुः शब्दः अनुडुः तत्र नुम् आगमः भवति। तत्र अनुडुः शब्दादेव नुमागमः स्यात् परनुडुः इत्यत्र न स्यात्। अस्मात् हेतोः अत्र आम् इति विधानस्य तथैव वर्तते। यद्यपि आम् इति विधानस्य विषये अनुडुः नुम् इत्यस्य विषये अनुड्वान् परम नड्वान् इति विषयः अत्र कृतः। तत्र नुम् विषये प्रयोजनं तत्र दत्तम्। अत्र तु आम् विषये प्रयोजनं दत्तं वर्तते। तत्र भिन्नतया विचारः वर्तते। नुम् विधानम् अन्यत्र वर्तते। एवं च अत्र किं नाम अनुडुः शब्दात्
तत्र नुम विधानस्य आम विधानस्य तत्र प्रयोजनद्वयं वर्तते। अत्र नुम विधानं भवति तत्र सावनुडुहा इति सूत्रेण। तो सावनुडुहा इति सूत्रेण नुम विधान विषये अनुडुहो नुम अनड्वान परमानाड्वान इति प्रयोजनं पूर्ववार्तिके दत्तम्। आम विषये चतुर्नडुहो राम उदात्तः इति अस्माभिः तत्र चतुर्नडुहो राम दत्तः आम विषये तत्र प्रयोजनम् उक्तं तत् समीचीनं नास्ति। वस्तुतः तत्र सावनुडुहा इति नुम विधान विषये तत् प्रयोजनं दत्तं वर्तते। अतः एतस्मिन् विषये अयं जनः क्षमां याचते। तत्र अत्र च आम विषये प्रयोजनं वर्तते, अत एव अत्र प्रयोगः तादृशः दत्तः वर्तते। तत्र अनड्वाः इति चत्वारः इत्यत्रापि आम विषये एव प्रयोजनं दत्तं वर्तते। चत्वारः परमचत्वारः अनड्वाः परमानड्वाः इत्येव तत्र अनड्वा नड्वाहो नड्वाः अत्र बहुवचनस्य रूपं दत्तं वर्तते। एवं त्रिशब्द विषये त्रिशब्दस्य स्थाने तत्र आम प्रत्यये सति त्रिस्त्रय इति त्रय आदेशः भवति, त्रयाणाम् इति रूपं निष्पद्यते। किन्तु परमत्रयाणाम् इति तत्र रूपं न स्यात् इति कृत्वा तस्यापि प्रयोगस्य सिद्धये अत्र येन विधिस्तदन्त सूत्रेण तदन्तविधि भवति। त्यदादिविधिस्भस्त्रादि स्त्रीग्रहणं च प्रयोजनम्। अत्रापि प्रयोजन विषये चिन्तनमस्ति। त्यदादिविधि त्यदादि नाम तत्र त्यदादि नाम इति भवति। एवमेव तत्र त्यदादि विषये एकं प्रयोजनम् अत्र सिद्ध्यति। अत्र एकं सूत्रं वर्तते, तत् कथयामि तावत्। तदोस सावनन्त्ययोः। तो तदोस सावनन्त्ययोः इति सूत्रस्य प्रवृत्तिरत्र भवति। सा च प्रवृत्ति केवलं सः इत्यत्रैव स्यात्, अतिसः इत्यत्र न स्यात्। तम अतिक्रान्तः इति अतिसः इति भवति। तेन अत्र एतस्य प्रवृत्तिर्न भवति। चेत् येन विधस्तस्य सूत्रस्य प्रवृत्तिर्जायते तेन अतिसः इत्यत्रापि तदोसा सावनन्त्ययोः इति सूत्रस्य प्रवृत्तिर्जायते। एवमेव भस्त्रका भस्त्रिका, निरभस्त्रका निरभस्त्रिका, बहुभस्त्रका बहुभस्त्रिका इत्यत्यापि बोध्यम्। अत्र किं भवति? अत्र एकं सूत्रं वर्तते। तत्र भस्त्रैषा जाग्यास्व न पूर्वाणामपि। अत्र तदन्त विधे सत्व भस्त्र तत्र अत्र भस्त्रादि शब्देभ्यः वस्त्रांत शब्देभ्यः अत्र किं भवति? अत्र टाफ भवति। प्रत्यस्थात् उदासीनेन तत् इत्त्वं जायते। तेन भस्त्रका भस्त्रिका यथा सिद्ध्यति तथैव निर्भस्त्रका निर्भस्त्रिका इत्यस्यापि सिद्धिर्जायते। एवमेव बहुभस्त्रका बहुभस्त्रिका इत्यत्यापि सिद्धिर्जायते प्रयोजनस्य सत्त्वात्। स्त्रीग्रहणं च प्रयोजनम्।
स्त्रीग्रहणं प्रयोजनं वर्तते तथा स्त्रियौ स्त्रियः इत्येवं भवति एवं राजस्त्रियौ राजस्त्रियः इत्यपि रूपं निष्पद्यते। तो एतत् सर्वं येन विधिस्तदन्तस्य इति सूत्र महिम्नैव वर्तते। अतः एतत् सूत्रस्य एतानि सर्वाणि प्रयोजनानि भवितुमर्हन्ति। वर्णग्रहणं च सर्वत्र, वर्णग्रहणं च सर्वत्र प्रयोजनं वर्तते। क्व सर्वत्र वर्तते प्रश्नः भवति। अंगाधिकारे च अन्यत्र च, अंगाधिकारेऽपि वर्णग्रहणस्य प्रयोजनं भवति, अन्यत्रापि भवति। अन्यत्र उदाहृतम् अर्थात अन्यत्र विषये उदाहरणं संजातम्। कुत्र तत्र तदन्त विधि विषये उगित वर्णग्रहणम् इति वर्जित इत्यादि विचारः पूर्वं संजातः, तस्मिन् विषये जातम्। अंगाधिकारे तस्य प्रयोजनं वर्तते अतो दीर्घो ये अदन्तांग से दीर्घ स्यात् यादौ प्रत्यये परे एवं सुपि च अन्तांग से दीर्घ स्यात् यादि सुपि परे। तो अत्र आभ्याम घटाभ्याम इत्यत्र आभ्याम इत्यत्र तु स्यात्, घटाभ्याम इत्यत्र न भवितुमर्हति। अतः तत् एतत् प्रयोजनं वर्णग्रहणे भवति। प्रत्ययग्रहणं च पंचम्याः, प्रत्ययग्रहणं च अपंचम्याः प्रयोजनं। यत्र प्रत्ययग्रहणं भवति तत्र अपंचम्याः विषये प्रयोजनं वर्तते। यथा अयोः इति सूत्रेण फग् भवति, तेन गार्ग्याणः इत्यत्र वात्स्यायन इत्यत्र स्यात्, परम गार्ग्याणः परम वात्स्यायनः इत्यत्र न स्यात् चेत् एतत् सूत्रं न स्वीक्रियते। अतः एतत् सूत्रस्य प्रयोजनं भवति, एतत् अयमपि प्रयोगः भवितुम् अर्हति। अपंचम्याः इति किमर्थम्? अपंचम्य इत्यस्य किं प्रयोजनं वर्तते? अर्थात् यत्र पंचम्याः प्रयोजनं भवति तत्र एतत् सूत्रं न प्रवर्तते। तेन किं भवति? यथा तत्र दृशत्तीर्ण परिषत्तीर्ण तत्र अदाभ्यां निष्ठातुनः पूर्वस्य च दः इति सूत्रेण अत्र तत्र दृशत् इति तकारस्य परिषत् इति तकारस्य तत्र नकारः न भवति। अन्यथा क्तान्तत्वेन तत्र क्तान्तान्तस्यापि ग्रहणात् अत्र दृशत् घटकस्य तकारस्यापि तत्र नकारः स्यात् इति अयं दोषः स्यात्। अतएव एतादृशः अत्र अपंचम्यः इति विषये तादृशं प्रयोजनं दत्तं वर्तते। अलैवानर्थकेन न अन्येन अनर्थकेन वक्तव्यम्। अर्थात अन्येन अनर्थकेन इति न वक्तव्यम्। अनर्थकस्य ग्रहणं न भवति। यथा किं प्रयोजनम्? हन ग्रहणे प्लीहन ग्रहणं मा भूत्, उद्ग्रहणे गर्भमुद्ग्रहणम्, गर्भमुद्भ्रहणम्, स्त्रीग्रहणे शस्त्रीग्रहणम्। तो एतेषां तत्र अर्थात् तत्र अल ग्रहणं यत्र भवति तत्र सार्थकस्य विग्रहणं भवति, अनर्थकस्य ग्रहणं न भवति। यथा अत्र पूर्वम् उक्तं वर्तते हन ग्रहणे प्लीहन घटकस्य हन इत्यस्य ग्रहणं न भवति। एवं उद्ग्रहणे गर्भमुद् ग्रहणम् इत्यस्य ग्रहणं न भवति। स्त्रीग्रहणे शास्त्री घटकस्य स्त्री इत्यस्य ग्रहणं न भवति। एवं संग्रहणे इति संग्रहणे शब्दग्रहणे पाय संग्रहण इत्यस्य ग्रहणं न भवति इति एवं वर्तते। यतो हि समूहः अर्थवान् भवति, समूह घटकः यः एकादेशः स अनर्थकः भवति इति कृत्वा अलैवानर्थकेन तदन्त विधि भवति एवं रूपेण तत्र उक्तं वर्तते। अग्रे पुनः विचारः भवति किमर्थम् इदम् उच्यते, अर्थात एतत् सूत्रस्य का आवश्यकता? पदाधिकार विषये तदन्त विधानाय अंगाधिकारे तदन्त विधि विधानाय एतस्य सूत्रस्य आवश्यकता भवद्भिः प्रतिपादिता। सा च तत्र स्थितिः या प्रयोग सिद्धिः
पदांगाधिकारे तस्य तदुत्तरस्य च तदुत्तरपदस्य च इति वार्तिकेनैव स्यात्। किमर्थमिदं सूत्रम्? इस सूत्रस्य का आवश्यकता इति कश्चन वक्तुम् अर्हति। इत्येव सिद्धं न चेदं तत् नापि तदुत्तरपदम्। किन्तु सर्वत्र तादृशस्य न चेदं तत् नापि तदुत्तरपदम्। तो एवं अत्र एतस्य वार्तिकस्य का आवश्यकता वर्तते? अत्र उच्यते तन्न वक्तव्यं भवति। अर्थात एतस्य सर्वत्र आवश्यकता न प्रतीयते। तर्हि किं करणीयं, किं पुनरत्र जाया? पदांगाधिकर्तस्य इत्येव सिद्धं भवितुमर्हति। एतानि यानि प्रयोजनानि दत्तानि सन्ति तेषाम् आवश्यकता नास्ति वा? किं पुनरत्र जाया, किं करणीयम् अत्र? भाष्यकारः कथयति तदन्त विधिरेव ज्यायाम्। अर्थात् सर्वत्र तदन्त विधिः एव स्वीकरणीयः। पदांगाधिकारी तस्य तदुत्तरपदस्य इत्यनेन भवितुमर्हति। इदमपि सिद्धं भवति परमाति महान् एतस्य सिद्ध्यते। एतद्धि नैव तत् नापि तदुत्तरम्। एतत् यत् तत्र तत्स्वरूपं तत्र तदुत्तरपदस्यापि स्वरूपम् एतस्य नास्ति। तेन पदांगाधिकारी तदुत्तरस्य पदस्य च एतस्य अत्र प्रवृत्तिर्न भवितुमर्हति इति कृत्वा परमाति महान् इत्यस्य सिद्धिः कथं स्यात्? फलतः तत्सिद्धये येन विधिस्तदन्तस्य सूत्रं तु आवश्यकमेव भवति। अनेन प्रतिपाद्यते। अनिनस्मन् ग्रहणानि च अग्रे तत्र प्रयोजनं दीयते। अनिनस्मन् ग्रहणानि चार्थवता चानर्थकेन च तदन्त विधिं प्रयोजयन्ते। अर्थात अन इन अस मन एतेषां शब्दानां यत्र ग्रहणं वर्तते तस्य यत् एते शब्दाः यस्य अन्ते भवन्ति तस्यापि ग्रहणं भवति। स्वतंत्रता एते प्रयुज्यन्ते तस्यापि ग्रहणं भवति। अर्थात अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः प्रवृत्तिः एतेषु विषये न भवति। अतएव अन्यस्मिन् ग्रहणानि च अर्थवता अनर्थकेन च अर्थवतः अपि ग्रहणं भवति अनर्थकस्यापि ग्रहणं भवति। यथा अत्र राजन् इति शब्दः वर्तते। राजन् घटकः यः अनुवर्तते सः अर्थवान् वर्तते। यतोहि अत्र राज्यरि धातोः राजदीतौ धातोः अत्र यः प्रत्ययः तस्य एव अवयवः अन् इति भवति। सामन् इत्यत्र यः अन् शब्दः सः अनर्थकः भवति। एवं इन इत्यत्र दण्डी इत्यत्र दण्डः अस्ति। दण्डी अत्र इनि प्रत्ययः तीन प्रत्ययः अर्थवान् वर्तते। अतः अर्थवतः तस्य ग्रहणं भवति। किन्तु वाग्मी इत्यत्र इग्मिन् प्रत्ययः तत् घटकः इनिति अनर्थकः भवति। किन्तु तस्यापि ग्रहणं भवति। एवं सुपयस इति अत्र यः अस् वर्तते सः अर्थवान् वर्तते यदि तत्र तादृशः प्रत्ययः। किन्तु सुश्रोतस् इत्यत्र तत्र यः अस् वर्तते सः अनर्थकः भवति। यतोहि तत्र तास् इति प्रत्यय तस् इति प्रत्ययः वर्तते। अतः अत्र तादृशः दोषः। एवं मन इत्यत्रापि अत्र सुपूर्वक श्री धातुः मनि प्रत्यय सुशर्मन् इति भवति। अतः अत्र शर्मन् इत्यत्र मन इति सार्थकः वर्तते। किन्तु सुप्रथिमन् इत्यत्र यत्र मन इति अनर्थकः वर्तते चेत् अत्र अर्थवतः एव ग्रहणं स्यात्। तेन राज्ञा दण्डी सुपयाः सुशर्मा एतेषां सिद्धिः स्यात्। किन्तु सामना वाग्मी सुश्रोता सुप्रतिभा एतेषां सिद्धिः न स्यात्। फलतः अत्र समेषां सार्थकानाम् अनर्थकानां ग्रहणं भवति तत्रापि। अतः अत्र सामना इत्यत्र वाग्मी इत्यत्र श्रोता इत्यत्र सुप्रतिमा इत्यत्र प्रवृत्ते एतस्य सूत्रस्य आवश्यकता तथा जायत एव।
एवं यस्मिन् विधिस् तदादवल ग्रहणे यस्मिन् विधिस् तदादौ इति वक्तव्यं भवति। किं प्रयोजनं वर्तते? अचिष्णु धातु भ्रुवां योरुवङ्गमौ तत्र अचि इत्यनेन अजादौ प्रत्यये परे इति रूपेण तदादि विधि सत्त्वात् तादृशं रूपते। अतः अजादौ प्रत्ययष्णु प्रत्यांतस्य धातुर्भृत्यस्य इवर्णान्तस्य उवर्णान्तस्य इवं उवं इति आदेशो भवतः तेन श्रियौ भ्रुवा श्रियः भ्रुवः तत् श्रियौ भ्रुवा इत्यत्र भवति। श्रियः भ्रुवः इत्यत्र न स्यात्। एवं रूपेण एतस्य सम्यक् व्याख्यानं भगवता भाष्यकारेण कृतम्। एतस्य सूत्रस्य बहूनि प्रयोजनानि सन्ति। तेषां सिद्धये एतत्सूत्रम् आवश्यकं भवति। एवं रूपेण एतत्सूत्र व्याख्यानं जायते। अपरं सूत्रं वर्तते वृद्धिर्यस्याचामादिस्तद्वृद्धम्। यस्य अचाम तत्र यस्य अचाम आदिः वृद्धं तस्य वृद्धि संज्ञं भवति, तत्र वृद्धि संज्ञा भवति। अत्र प्रश्नः भवति यत् एतस्मिन् सूत्रे यत् वृद्धि इति पदस्य ग्रहणं वर्तते तस्य किं प्रयोजनम्? यतोहि अत्र यस्य आदिः यतः स्वयं वृद्धः भवति तर्हि तेनैव रूपेण तत्र दीर्घस्यैव अर्थात् अत्र वृद्धिः एवं तत्र वक्तुं शक्यते। तर्हि प्रश्नः भवति चेत् वृद्धिशब्दः अत्र न पठेत कथं वृद्धसंज्ञा तस्य भवितुमर्हेत् इति प्रश्नः भवति। वृद्धिग्रहणं न चेत् तर्हि सर्वस्य वृद्धिसंज्ञा न भवति। कथं सर्वस्य वृद्धिसंज्ञा न स्यात्? यस्याचामादिर्भिन्न जातीयः हल तद्वृद्ध्यम् इति अजादि व्यावर्तितं स्यात्। तो एवं विचाराय अत्र प्रश्नः जातः कि वृद्धिग्रहणं किमर्थम्? यस्याचामादिस्तद्वृद्ध्यम् इत्युच्यमाने दात्ताः रक्षिताः अत्रापि प्रसज्येत इति दोषः दत्तः वर्तते। अर्थात् अत्र दात्ताः राक्षिताः अत्र दा यस्याम् अत्र दा इति घटकः आकारः सः उदात्तः, राक्षित्यत्र रा घटकः आकारः तत्र वर्तते। अत्रापि एतेषां तत्र वृद्ध संज्ञा स्यात्। तर्हि किं करणीयम्? वृद्धिग्रहणे क्रियमाणे पुनः दोषः न भवति। यदा वृद्धिग्रहणं क्रियते तदा दोषः न भवति। यतोहि अत्र सूत्रस्य अर्थः वर्तते यस्य समुदायस्य अचाम मध्ये आदिः वृद्धिः तद्वृद्धसंज्ञं जायते। अत्र दत्त शब्दः क्रिया शब्दः वर्तते, न तु तत्र नामधेय शब्दः। नामधेय विषये अत्र वृद्ध संज्ञा करणीया भवति। एवं तत्र राक्षितः इत्यत्र विराक्षित इति शब्दः तत्र क्रिया शब्दः वर्तते, तत्तस्य ग्रहणं न भवति इत्यर्थः वृद्धि संज्ञा। यतोहि वृद्धि संज्ञा स भवतु वरि तस्य ग्रहणम् अत्र जायते। अथ यस्य ग्रहणं किमर्थम्? यस्य इति पदस्य किं तात्पर्यं वर्तते? वृद्धिर्यस्याचामादिस्तद्वृद्धम्। यस्य इति कथनस्य का आवश्यकता वर्तते? तदा उच्यते यस्य इति व्यपदेशाय।
तो यस्य इति ग्रहणं वर्तते व्यपदेशाय अर्थात व्यवहाराय। विशिष्टः अपदेशः व्यवहारः, विशिष्टः अपदेशः व्यपदेशः, विशिष्ट व्यवहारः। यस्य इति विशिष्ट व्यवहाराय ग्रहणं वर्तते। अन्यथा तत्र कस्य परामर्शः स्यात्, तत्शब्देन तत्र कस्य प्रत्यवमर्शनं स्यात्। अतएव अत्र यस्य इति शब्दस्य, यतोहि तत् शब्दः से प्रयोगः अग्रे वर्तते। यस्य तत् तत्र यत्तद्भ्यां तत्र ग्रहणं यस्य भवति तस्य वृद्धिसंज्ञा जायते। अथ अच् ग्रहणं किमर्थं वर्तते? यस्या वृद्धिर्यस्य अचाम आदि। अत्र अच् ग्रहणस्य कः अर्थः? वृद्धिर्यस्यादिस्तद्वृद्धिम् इत्येव सूत्रं स्यात्। तदा उच्यते एतेव सूत्र स्वीकारे औपगवीयः ऐतिकानीयाः। अत्र तु भवितुमर्हेत्, किन्तु गार्गीयः वास्य इत्यत्र न स्यात्। तात्पर्यं किम्? यस्य समुदायस्य आदिः वृद्धिः वर्तते तस्य ग्रहणं तु भवितुमर्हति। यथा अत्र औपगवीयः ऐतिकानि इत्यत्र औ ऐ इति वृद्धिसंज्ञकः, वृद्धिसंज्ञकौ वर्णौ वर्तेते, तर्हि तस्य ग्रहणं स्यात् समुदायस्य। किन्तु गार्गीया वाच्य इत्यत्र आदिः वर्तते, वर्णः गकारः अर्थात् हल वर्तते। अनयोः ग्रहणं न स्यात्, तेन अत्र छ प्रत्ययः न स्यात्, तेन गार्गीयः वास्यः इति रूपस्य सिद्धिः न स्यात्। अतः अत्र अच् ग्रहणं वर्तते। अच् ग्रहणेन औपगवीयः इत्यस्यापि ग्रहणं भवति, ऐतिकायनीयः इत्यस्यापि ग्रहणं भवति, गार्गीयः वास्यः इत्येषाम् अनयोरपि ग्रहणं भवति। प्रश्नः भवति पुनः, अथ आदिग्रहणं किमर्थम्? आदिग्रहणं किमर्थं वर्तते? अतः एतत् समाधानं भाष्यकारः ददाति। वृद्धिर्यस्याचां तद्वृद्धं, केवलम् इत्थमेव उच्यते। तदा सभासन्नयने भावः साभासन्नयनः इति यः प्रयोगः वर्तते, एतस्यापि अत्र भाघटकस्य आकारस्य तत्र वृद्धिसंज्ञा स्यात्। वृद्धसंज्ञायां जातायाम् अत्र तत्र छ प्रत्ययः प्रसज्येत। यदा आदिग्रहणं क्रियते तर्हि सभासन्नयने भवः इत्यत्र स घटकः आकारः सः वृद्धिः नास्ति इति कृत्वा तत्र एतत् सूत्रस्य प्रवृत्तिर्न जायते। एवम् एतस्य सम्पूर्ण सूत्रस्य यानि पदानि सन्ति तेषां प्रयोजनम् अत्र विचारितं वर्तते। अग्रे विचारः भवति एतत् सूत्रम् आवश्यकम् अस्ति वा न वा इति विचारः सञ्जायते। वृद्धसंज्ञायाम् अजसन्निवेशादनादित्वम्, वृद्धिसंज्ञायाम् अजसन्निवेशात् आदिः इत्येतत् नोपपद्यते, न हि अचां सन्निवेशः अस्ति। अर्थात वृद्धसंज्ञायाम् अच सन्निवेशात् अज सन्निवेशात् आदि इत्येतत् नोपपद्यते। यतोहि किमस्ति, वृद्धसंज्ञायाम् अच असन्निवेशात् अर्थात अच इत्यस्य सन्निवेशः न स्यात्, तर्हि आदिः इत्यस्य उपपत्तिः न भवितुमर्हति। न हि अचां सन्निवेशः अस्ति, यतोहि सर्वत्र आदौ अचां सन्निवेशः नास्ति। सर्वस्य प्रातिपदिकस्य तत्र अज्झल समुदाय रूपत्वात् एतत् कथनं वर्तते। अचाम इत्यनेन केवलम् अचाम समुदाय सन्निवेशः निर्दिष्टः स्यात्। पूर्वापर्येण हि अवस्थानं सन्निवेशः कथ्यते, स च केवलम् अचाम नास्ति इति कृत्वा एतादृशः विचारः अत्र प्रवर्तते। तत्र पुनः विचारः भवति, न चैवं विज्ञायते अजेव आदिः इति अजादिः, तत्र अजेव आदिः इति अजादिः इति तत्र स्यात्। तो एवं तत्र
वक्तुं शक्यते न वा? उच्यते नैवं शक्यते। तर्हि इहैव प्रसज्येत औपगवीय ऐतिकारैः न स्यात् गार्ग्या वास्या इति। अतः एकान्तादित्वं तर्हि विज्ञायते, अर्थात केवल एकान्तत्वेन आदि इत्यस्य ग्रहणं स्यात्। तदा उच्यते एकान्तादित्वे च सर्वप्रसंगः। एकान्तादित्वे तत्र सर्वत्रापि स्यात्। आदौ चेत् भवेत् तदापि, अन्ते भवेत् तदापि। तेन यः स्यात् सभासन्नयने भवः साभासन्नयनः, अत्रापि प्रसंगः स्यात्। तदा उच्यते सिद्धम् अजाकृति निर्देशात्। सिद्धम् एतत् कथम् अजाकृतिर्निर्दिश्यते। यत्र अत्र अजादिः आकृतिः अतः सर्वान् तत्र सर्वान् आदाय तथा प्रवृत्तिर्भवितुमर्हति। तदा उच्यते एवमपि व्यञ्जनैर्व्यवहितान् न प्राप्नोति, अर्थात व्यञ्जनानां विधानात् आकृतित्वे तस्य ग्रहणं न स्यात्। चेदुच्यते व्यञ्जनस्य अविद्यमानत्वं यथान्यत्र, अर्थात व्यञ्जनस्य अविद्यमानोद्भावः वक्तव्यः स्यात्। यथा स्वर विषये तत्र व्यञ्जनानां तत्र अविद्यमानोद्भावः तथैव अत्रापि स्यात्। अन्यत्र व्यञ्जनस्य विद्यमानोद्भावः भवति स्वर विषये, क्व अन्यत्र स्वरे। तो एवं रूपेण कश्चन विचारः सञ्जातः। वस्तुतः तत्र सर्वेषां पदानां पदकृत्य विचारे तादृशः स्वरूपः विचारितः, स्वरूपविशेषः, तेन अनुसारेण कार्यं भवति। अत्र पुनः विचार्यते वा नामधेयस्य, अर्थात नामधेयस्य वृद्ध संज्ञा कथनीया विकल्पेन स भवति। तेन देवदत्तः देवदत्तीयाः इत्यत्र भवति छ प्रत्यय, तत्र वृद्ध संज्ञायां जब वृद्धा च छ प्रत्यय देवदत्तीयः इति भवति। यदा छ तत्र वृद्ध संज्ञा न जाए तदा दैवदत्ता होती। एवं यज्ञदत्तीयाः याज्ञदत्ताः। गोत्रोत्तर पदस्य च गोत्रोत्तर पदस्य वृद्ध संज्ञा वक्तव्या। यथा कंबलचाराणीयाः ओदनपाणिनीयाः घृतरौढीयाः एते तत्र एते तत्र प्रयोगाः तत्र दत्ताः वर्तन्ते। एते सर्वे तत्र गोत्रोत्तर शब्दाः वर्तते। यथा कंबलचारिणी तत्र चारायणी इति शब्दः गोत्रवाचकः, ओदनपाणिनि पाणिनि शब्दः गोत्रवाचकः, घृतरौढीयाः तत्र रौढी शब्दः गोत्रवाचकः। तो गोत्रान्ताः एते शब्दाः सन्ति। एतेषां वृद्धसंज्ञायां जातायाम् अत्र छ प्रत्ययः भवति। गोत्रान्ताद्वा असमस्तवत्, गोत्रान्ताद्वा असमस्तवत् प्रत्ययो भवति इति वक्तव्यम्। एतस्यापि उदाहरणं तत्र उदाहरणानि पूर्वानि एव सन्ति। एतानि एव उदाहरणानि एतस्यापि सन्ति। असमस्तवत् प्रत्ययो भवति। तो किम अविशेषेण किम सर्वत्र सामान्येन प्रवर्तते नेत्याः, अर्थात सामान्य नहीं वर्तते। जिह्वाकात्य हरितकात्य वर्च्यम, जिह्वाकात्य हरितकात्य इति शब्दः, जिह्वाकात्यम हरितकात्यम इति शब्दौ वर्जयित्वा तत्र प्रवर्तते। अत्र तु केवलम् अण् प्रत्ययः भवति। जिह्वाकाताः हरितकाताः इति। किं पुनरत्र जायः, अर्थात किं करणीयम्, अर्थात गोत्रोत्तर पदस्य च इत्यस्य स्वरूपं स्वीकरणीयम्। गोत्रान्ताद्वा असमस्तवत् एतस्य रूपं स्वीकरणीयं वा? तदा उच्यते गोत्रान्ताद्वा असमस्तवत् इत्येव ज्यायः, अर्थात एतदेव स्वरूपम् एतत् स्वीकरणीयम्। इदमपि सिद्धं भवति। पिङ्गलकाण्वस्य छात्राः पैङ्गलकाण्वाः इत्थं वृद्धिर्यस्य चावस्तद्वृद्ध्यम् इति सूत्रस्य विचारः संपद्यते। एवमेव अग्रे सूत्रं वर्तते त्यदादीनि च। एतदपि सूत्रं तत्र वृद्ध संज्ञा बोधकं सूत्रं वर्तते। अत्रापि उच्यते एतानि त्यदादिगणि पठितानि पदानि सर्वाणि तान्यपि तत्र वृद्ध संज्ञकानि भवन्ति।
यस्याम अचाम आदि ग्रहणम अनुवर्तते उताहो न इति प्रश्नः भवति। यतो हि वृद्धिर्यस्याचामादिस्तद्वृद्धम इति सूत्रम वर्तते। तो एतस्य सूत्रस्य तत्तदादीनि च इति सूत्रे यथा वृद्धम इति पदम अनुवर्तते तथैव यस्याचामादिस एतस्यापि समुदायस्य अनुवृत्ति अत्र भवति वा न वा भवति इति विचारः। किंचातः अर्थात तेन अनुवृत्तौ सत्यां कः दोषः लाभो वा वर्तते। उच्यते यदि अनुवर्तते इह च प्रसज्ये त्वत्पुत्रस्य छात्रः त्वात्पुत्रः मात्पुत्रः इह च न स्यात् त्वदीयः मदीयः। अतः अत्र यस्याचामादिः इति समुदायस्य अत्र ग्रहणं न भवति। अथ निवृत्तम एंग प्राचाम देशे यस्याचामस्य ग्रहणं कर्तव्यम्। तत्र चेत अत्र निवृत्ति क्रियते एंग प्राचाम देशे यच्चावते इति ग्रहणं तत्र कर्तव्यं भवति। तर्हि अत्रापि अनुवर्तनं करणीयं। तर्हि अनुवर्तते किं कथं त्वात् पुत्रः मात्पुत्रः तत्र किं स्यात्। उच्यते संबंधम अनुवर्तिष्यते। ये वृद्धिर्यस्यावाजिस्तद्वृद्धम् त्यदादीनि च वृद्धि संज्ञानि भवन्ति। वृद्धिर्यस्याचावास्तद्वृद्धम् एंग प्राचाम देशे यस्यास्तद्वृद्ध ग्रहणम् अनुवर्ते वृद्धि ग्रहणं निवृत्तम्। तद यथा कश्चित् कांतारे समुपस्थे सार्थम उपादत्ते स यदा निष्कांतारी भूत भवति तदा सार्थम जहाति। किं तात्पर्यम् एतस्य। अर्थात संबंधम अनुवर्तिष्यते। संबंधस्य अनुवृत्तिर्भवति। वृद्धिर्यस्यावस्तद्वृद्धं त्यदादीनि च वृद्धि संज्ञानि भवन्ति। एवं रूपेण यस्याम आदि अच वृद्धि तद्वृद्धं भवति। त्यदादिगण पठितानि पदानि सर्वाणि वृद्धि संज्ञानि भवन्ति। वृद्धिर्यस्यावस्तद्वृद्धं भवति एंग प्राचाम देशे। तो एवं रूपेण यस्य अचाम आदि ग्रहणम अत्र अनुवर्तते कुत्र एंग प्राचाम देशे तेन किंतु अत्र वृद्धि ग्रहणम अनुवर्तते। वृद्धि ग्रहणं निवृत्तं भवति। अत्र वृद्धि ग्रहणं अनुवर्तते। तेन किं स्यात् कश्चित् कांतारे समुपस्थे सार्थम उपादत्ते। यथा तत्र कश्चित् कांतारे प्रवृत्ते समुपस्थिते सार्थम उपादत्ते किंतु यदा सः निष्कान्तरीभूता भवति तदा सार्थम अपि जहाति। एवमेव यस्य शब्दस्य अर्थ विधाने यस्य पदस्य अनुवर्तनस्य आवश्यकता भवति तत्पदं तस्मिन् सूत्रे अनुवर्तते। यस्मिन् सूत्रे तस्य आवश्यकता न भवति तत्सूत्रं तत्र न अनुवर्तते इति सिद्धान्तः। एवं रूपेण एतत्सूत्रस्य व्याख्यानं सम्पद्यते। अग्रे सूत्रं भवति एंग प्राचाम देशे। एंग प्राचाम देशे शैशिकेषु इति वक्तव्यम्। अर्थात् शैशिकेषु एंग प्राचाम देशे। तो ये स प्राचाम देशे यत्र एंग वर्तते आदौ यस्य आदौ अच एंग वर्तते देशवाद तस्य तत्र वृद्धि संज्ञा भवति। यथा सैपुरिकी सैपुरिका स्कौन गरिकी स्कौन गरिका। तो अत्रापि वृद्धि संज्ञा भवति। तेन अत्र कार्यं प्रवर्तते। एवं रूपेण एतस्य महाभाष्य ग्रंथस्य तत्र नवान्विक भागस्य अर्थात प्रथमाध्यायस्य प्रथमपादस्य व्याख्यानं सम्पद्यते। श्वः अत्र नवान्विक भाष्य विषये ये विचाराः समागताः तेषां संक्षेपेण कथनं वयं विधास्यामः। यतोहि अद्य सम्पूर्णः विचारः सञ्जातः पादस्यापि सम्पूर्णता सञ्जाता। अतः अत्रे विरम्यते। सर्वेभ्यो नमः।
जयतु संस्कृतम, जयतु भारत।